अभिवादये अहमस्मि विभाविष्टः त्रिभवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन् अथ वार्ताः स्वतंत्रता प्राप्तेरनन्तरं देशे समान कर व्यवस्था प्रवर्तनाय वस्तु सेवा कर विधेयकं लोकसभायां विस्तृत परिचर्चायाः अनन्तरं सम्बद्ध विधेयक चतुष्टयेन सह पारितम् गतदिने सप्तहोरात्मक परिचर्चायाः अनन्तरं वित्तमन्त्रिणा अरुण जेटलिना प्रतिपादितं यत् अनेन महार्घतायां वृद्धिः नैव भविष्यति प्रधानमन्त्रिणा नरेन्द्रमोदिना एतदर्थं देशवासिभ्यः वर्धापनानि वितरितानि राज्यसभायां एषमः वित्त विधेयक परिचर्चितम् वित्तमन्त्रिणा अरुण जेटलिना कांग्रेस दलं समेत्य राजनीतिक दलानि अध्यर्थितानि यत् तानि राजनीतिक दलेभ्यः अंशदान प्रकरणे प्रशासनस्य पदक्षेपानां समर्थनं कुर्वन्तु वित्तमन्त्रिणः प्रत्युत्तरस्य अनन्तरं विपक्षस्य संशोधनानि मतविभाजनानन्तरं स्वीकृतानि विधेयकमिदं लोकसभायै प्रत्यावर्तितम् श्री जेटली आधारपत्रस्य विविध योजनानां कृते अनिवार्यता प्रसंगे अवोचत् यत् आधारपत्रस्य निजतायाः दुरुपयोगः दण्डनीयः भविष्यति अनुसूचित जाति अनुसूचित जनजाति पश्चवर्ती वर्ग अल्पसंख्यक आयोगे नियुक्तिम् अवलम्ब्य तृतीय दिवसे अपि राज्यसभायां वाचा वाचिम् अभिलक्ष्य उपसभापतिना विषयेऽस्मिन् अद्य परिचर्चायै आश्वासनं प्रदत्तम् सामाजिक न्याय अधिकारिता मन्त्रिणा थावरचन्द गहलोतेन प्रोक्तं यत् निर्वाचन आचार संहितायाः प्रवर्तन कारणेन नियुक्तिषु विलम्बः अभवत् दिल्ली विश्वविद्यालयस्य दक्षिणीय परिसरे कलासंकायस्य संस्कृत विभागेन मार्च मासस्य 28-29 च दिवसयोः द्विदिवसव्यापिनी राष्ट्रिय संगोष्ठी समायोजिता यस्यां भारतीय परम्परायां भाषा चिन्तनम् इति विषये नैकैः राष्ट्रिय स्तरैः विद्वद्भिः सारगर्वितं व्याख्यानं प्रस्तुतम् उत्तर प्रदेशे योगी प्रशासनेन त्वरित क्रियान्वयनं प्रारब्धम् कृषकाणां ऋणमुक्ति विषये उपवेशनानि समनुष्ठीयन्ते पूर्व प्रशासनयोः वञ्चना प्रकरणानां अन्वेषणं विधीयते जून मासस्य 15 दिनाङ्कं यावत् परिवहन मार्गाणां गर्त मुक्ति विधानादेशोऽपि प्रदत्तः उत्तर प्रदेशस्य ग्रेटर नोएडा क्षेत्रे अफ्रीकीय नागरिकेषु दुराचार प्रकरणानि समेधन्ते आरक्षिभिः प्रकरणानां शीघ्र समाधानं समाश्वासितम् भ्रष्टाचार प्रकरणे कर्णाटकस्य पूर्व मुख्यमंत्री द्वयं विरुद्ध कार्यान्वयने त्वरता विधीयते उच्चतम न्यायालयेन धर्मसिंहं एचडी कुमारस्वामिनं च विरुद्ध लौह अयस्क खनन प्रकरणे विशेषान्वीक्षण दलीय अन्वेषणादेशः प्रदत्तः देशे अप्रैल मासस्य प्रथम दिनांकात् BS3 इति मानकात्मक वाहनानि प्रतिषिद्धानि भविष्यन्ति उच्चतम न्यायालयेन जनानां स्वास्थ्यं निध्याय निर्णयोऽयं स्वीकृतः उच्चतम न्यायालयेन राष्ट्रिय राजमार्गं निकषा मद्यशाला पिधानादेशः प्रदत्तः मार्ग दुर्घटना प्रकरणानि नितरां वर्धन्ते आदेशस्य पूर्णतः क्रियान्वयनं शीघ्रमेव भविष्यति प्रकरणेऽस्मिन् वादश्रवणं प्रचलति दिल्लीच्च न्यायालयेन विगतशताब्दस्य सिख उपद्रव प्रकरणे सुल्तानपुर दिल्ली कैंट क्षेत्र सम्बद्ध पञ्च प्रकरणानाम् अन्वीक्षणादेशः प्रदत्तः तत्रैव केन्द्रीयान्वीक्षणाभिकरणेन कांग्रेस दलस्य सज्जन कुमार बलवान खोकरयोः दण्डस्य पुनरान्वीक्षणम् अभियाचितम् सूचना प्रसारण सचिवेन अजय मित्तलेन दिल्लीस्थ भारतीय जनसंचार संस्थानस्य सामुदायिक रेडियो केन्द्रम् राष्ट्राय समर्पितम् अवसरेऽस्मिन् 10-दिवसीय विशेष प्रशिक्षणस्य शुभारम्भोऽपि विहितः उत्तर प्रदेशस्य सांस्कृतिक राजधान्यां वाराणस्यां G20 देशानां आर्थिक समितेः द्विदिवसीय उपवेशनं सम्पन्नम् अभवत् उपवेशने वर्तमान वैश्विक आर्थिक स्थितौ परिचर्चा सञ्जाता क्रिकेट क्रीडकस्य महेन्द्र सिंह धोनिनः आधारपत्र सम्बद्ध सूचना सार्वजनीकरण प्रकरणस्य प्रशासनेन अन्वीक्षणं विहितम् प्रकरणेऽस्मिन् सम्बद्ध समवायः 10 वर्षाणि यावत् प्रतिबन्धितः
रियो ओलंपिक स्पर्धायां रजत पदक विजेत्री पीवी सिंधु इंडियन ओपन सुपर सीरीज श्रृंखलायां अरुंधति पंतावने इत्यमुं पराजितवती, तत्रैव साइना नेहवालः चीनी ताइपे दलस्य चिया स्विन ली क्रीडिकां पराजितवती। वार्ता संस्करणम् एतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मंगलम्।